चिप्लुणकर महानसे हार्दं स्वागतम्। अद्य वयं नारिकेल वटक निर्माण प्रक्रियां जानीमः। तत्रादौ नारिकेल वटक निर्माणे प्रयुज्यमानस्य नारिकेलस्य गुणान् आयुर्वेद शास्त्रानुसारं जानीमः। नारिकेलो गुरुस्निग्धः शीतपित्तविनाशनः अर्धपक्वस्तृषाशोषशमनो दुर्जरपरम्। एवं नारिकेलः गुरुः स्निग्धः शीतलः पित्तनिवारकश्च भवतीति, तथैव कोमलनारिकेलः तृषानिवारकः शुष्कतानिवारकः अजीर्णदोषनिवारकश्च भवतीति आयुर्वेदे प्रोक्तम्। इतः परं वयं नारिकेलवटकं निर्मामः। आदौ मिश्रकपात्रे घंटा चतुष्टयं यावत् निमज्जितान् तण्डुलान् स्थापयन्ति अस्मि। अत्रैव आघर्षितं नारिकेलं हरितमरीचिकां जीरकं च संयोज्य जलं विना पेषणं कुर्मः। अधुना एकस्मिन् पात्रे पिष्टं स्थापयामः। पेषणावसरे जलं आवश्यकं चेत् किञ्चित् स्थापयितुं शक्यते, मया न स्थापितम्। इदानीम् अत्रैव तण्डुलचूर्णं लवणं च संयोज्य सम्यक् मिश्रणं कुर्मः। पिष्टस्य मिश्रणावसरे जलम् आवश्यकं चेत् किञ्चित् योजयितुं शक्यते, जलम् अधिकं मा योजयन्तु। अधुना नारिकेलवटकनिर्माणार्थं पिष्टं सज्जम्। इदानीं पिष्टस्य लघुगोलान् निर्मामः। अधुना वस्त्रमेकम् आर्द्रीकृत्य एवं प्रसार्य अस्योपरि पिष्टगोलान् एवं रीत्या स्थापयामः। अधुना आर्द्रीकृतवस्त्रस्य अपरभागस्य अग्रभागं स्वीकृत्य एवं रूपेण पिष्टगोलानाम् उपरि उटीकुर्मः। इदानीं लघुस्थालिकया एवं रीत्या गोलानां नोदनं कुर्मः। वटकानां भर्जनं यावत् पिष्टे आर्द्रत्वं भवेत् इत्यतः अत्र आर्द्रीकृतस्य वस्त्रस्य उपयोगः कृतः। अधुना वस्त्रम् अपसार्य एकैकं वटकं तैले भर्जयामः। पार्श्वपरिवर्तनं विधाय समीचीनतया भर्जयामः। अधुना स्वादिष्टः नारिकेलवटकः भोक्तुं सज्जः अस्ति।